मम नाम विकासचुरा। अहं केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री महाराजा रणवीर सिंह परिसरस्य शिक्षाशास्त्र विभागः छात्रः अस्मि। अधुना मम विषयः अस्ति प्राचीन भारते पर्यावरण संरक्षण उपायाः। प्रस्तावना अस्ति प्राचीनकाले भारतदेशे पर्यावरणस्य संरक्षणम् अत्यन्तं महत्त्वपूर्णम् आसीत्। मानवाः प्रकृतेः सह सहजीवनं कुर्वन्ति स्म। ते वनानि नद्यः पर्वतान् पशून् च देवतारूपेण पूजयन्ति स्म। एतेन पर्यावरणस्य सन्तुलनं स्वाभाविकतया रक्षितं। पर्यावरणस्य स्वरूपमस्ति पर्यावरणं नाम वायु जलं भूमिः अग्निः आकाशः वनस्पतयः पशवः च एते सर्वे मिलित्वा जीवनस्य आधारः भवन्ति। प्राचीनभारते पर्यावरणसंरक्षणस्य उपायाः वृक्षपूजा। प्राचीनभारते वृक्षाणां विशेषः आदरः आसीत्। पीपलः वटवृक्षः तुलसी इत्यादयः पूजनीयाः आसन्। वृक्षपूजया वृक्षछेदनं न्यूनं भवति स्म। वनसंरक्षणं फरेस्ट कन्वर्सेशन्। वनानि देववनानि इति कथ्यन्ते स्म। तत्र वृक्षछेदनं निष्पद्धम् आसीत्। ऋषयः आश्रमेषु वसन्तः वनसंरक्षणं योगदानं कुर्वन्ति स्म। जलसंरक्षणं नद्यः सरांसि कूपाः च पवित्राः मन्यन्ते स्म। जनाः जलं न दूषयन्ति स्म। जलमेव जीवनम् इति भावना आसीत्। पशुपक्षी संरक्षणम् अहिंसा परमो धर्मः इति सिद्धान्तः आसीत्। पशूनां हिंसा न कर्तव्या इति शिक्षां दीयते स्म। गायः हंसाः मयूराः च पूजनीयाः आसन्। यज्ञप्रथा। यज्ञः पर्यावरणशुद्धये क्रियन्ते स्म। यज्ञे वायुशुद्धः भवति इति विश्वासः आसीत्। धर्मशास्त्राणि एव नियमाः। धर्मशास्त्रेषु पर्यावरणसंरक्षणस्य नियमाः निर्दिष्टाः सन्ति। वृक्षछेदनं जलदूषणं च पापरूपेण दृष्टम्। नमो नमः। धन्यवादः।